श्रीमातंगी स्तोत्रम 3। नमामि वरदां देवीं सुमुखीं सर्वसिद्धिदां सूर्यकोटिनिभां देवी वह्निरूपां व्यवस्थितां रक्तवस्त्रनितम्बां च रक्तमाल्योपशोभितां कुञ्जाहारस्तनाढ्यन्तरां परं ज्योतिस्वरूपिणीं मारणं मोहनं वश्यं स्तम्भनाकर्षदायिनी मुण्डकर्त्रीं शरावामां परं ज्योतिस्वरूपिणीं स्वयंभु कुसुमप्रीतां ऋतुयोनिनिवासिनीं शवस्तां स्मेरवदनां परं ज्योतिस्वरूपिणीं रजस्वलाभवे नित्यं पूजेष्टफलदायिनी मध्यप्रियं रतिमयीं परं ज्योतिस्वरूपिणीं शिवविष्णुविरञ्चिनां साध्यां बुद्धिप्रदायिनीम् असाध्यं साधिनीं नित्यां परं ज्योतिस्वरूपिणीं रात्रौ पूजाबलयुतां गोमांस रुधिरप्रियां नानालङ्कारिणीं रौद्रीं पिशाचगणसेविताम् इत्यष्टकं पठेद्यस्तु ध्यानरूपं प्रसन्नदेहि शिवरात्रौ व्रते रात्रौ वारुणी दिवसेऽपि वा पौर्णमास्याममावास्यां शनि भौमदिने तथा सततं वा पठेद्यस्तु तस्य सिद्धि पदे पदे इति एकजटा कल्पलतिका शिवदीक्षयान्तर्गतं श्रीमातङ्गी स्तोत्रम्।